ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य हल्सन्धिप्रकरणं पठन्तः स्मः। हल्सन्धिप्रकरणस्यापि अस्माकं क्रमे तत्र नवमः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे वयं तत्र नश्चापदान्तस्य झलि इति सूत्रस्य एकम् उदाहरणं, अवशिष्टम् एकम् उदाहरणं प्रत्युदाहरणविचारं च तत्र दृष्टवन्तः। तत्र अपदान्तस्य मस्य अनुस्वारो भवति झलि परतः, तस्य उदाहरणम् अस्माभिः दृष्टम् आक्रंस्यते इति। एवमेव झलिति यदि नोच्येत तर्हि नम्यते इत्यत्रापि अझल्वर्गत्वे सत्यपि, नाम यकारः झलि नान्तर्भवति इति कृत्वा तत्र मकारस्य अनुस्वारः स्यात्, तन्मा भूत्, एतदर्थं झलि इत्युक्तम्। ततश्च सूत्रं पठितम् अनुस्वारस्य यै परसवर्णः इति। नाम अनुस्वारः यः अस्ति तस्मात् परतः यै प्रत्याहारस्थः यदि कश्चन वर्णः भवति तर्हि तस्य अनुस्वारस्य स्थाने परसवर्णः भवति इति तस्य अर्थः। क्रमशः अङ्कितः, अञ्चितः, कुण्ठितः, शान्तः, गुम्फितः इत्यादीनि उदाहरणानि दृष्टानि। तत्र प्रसङ्गवशात् कुर्वन्ति इति क्रियापदे, विशिष्टे क्रियापदे तत्र णत्वापत्तिं प्रकटय्य असिद्धत्वात् णत्वम् अस्माभिः निवारितम्। नाम तत्र परसवर्णत्वेन नकारः भवति लब्धः, सः नकारः अणत्वशास्त्रदृष्टौ असिद्धः भवति इति कृत्वा अनुस्वारस्य तु णत्वं नोच्यते, तत्र नकारस्य एव णत्वम् उच्यते इति कृत्वा णत्वशास्त्रस्य दृष्टौ परसवर्णमेव न सिद्धं, तस्य असिद्धत्वात् तर्हि णत्वमपि कथं वा कर्तुं शक्येत, णत्वं तर्हि न भवति। एवञ्च कुर्वणति इत्यत्र रसाभ्यां णोनः इति वा अथवा तदेव अट्कुवाङ्नुं व्यवायेपि इति सूत्रेण इत्यनेन एव सूत्रेण तत्र णत्वं तु नैव शङ्कनीयम् इति विशिष्टः कश्चन सिद्धान्तः तत्र अस्माभिः पठितः। ततश्च पदान्ते विकल्पेन अनुस्वारः भवतु एतदर्थं सूत्रम् अस्माभिः आरब्धं वापदान्तस्य इति। तस्य सूत्रस्य अर्थः अस्माभिः दृष्टः। पदान्तस्य अनुस्वारस्य यै परे परसवर्णो वा स्यात्, विकल्पेन परसवर्णः भवति इति। एवञ्च गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः एवम् आसीत्, अनुस्वारस्य यै परसवर्ण इत्यनुवर्तते तदाह पदान्तस्य इत्यादिना इति एतावान् विषयः गतपाठे अस्माभिः पठितः। तदधुना वापदान्तस्य इत्यस्य सूत्रस्य उदाहरणानि द्रक्ष्यामः। उदाहरणानि च तत्र इत्थं भवन्ति। आद्यम् उदाहरणं भवति त्वं करोषि इति। पक्षे त्वं करोषि इति कथयति व्याख्याता, त्वं करोषि इति स्थिते त्वम् इत्यत्र म अस्ति अन्ते खलु, तत्र युष्मच्छब्दस्य द्वितीयाविभक्तेः एकवचने त्वम् इति रूपं भवति। तच्च अस्माभिः शब्दाधिकारप्रकरणे पठिष्यते, एवं खलु। तर्हि
त्वं करोषि इति स्थिते कथयति मोनुस्वारः नाम मकारस्य अनुस्वारो भवति। यतः मोनुस्वारः इत्यस्य सूत्रस्य सर्वाणि निमित्तानि अत्र वर्तन्ते इति कृत्वा। एवं किल? कथयति परसवर्णो ङकारः नाम अनुस्वारस्य स्थाने वापदान्तस्य इत्यनेन परसवर्णः ङकारः भवति। यतः कवर्गः अस्ति, कवर्गस्थः ककारः परतः वर्तते, तस्य सवर्णः अनुनासिकः ङकारः अस्य अनुस्वारस्य स्थाने भवति। अतः तत्र त्वं ङ करोषि इति एकं रूपं सिद्ध्यति। अग्रे कथयति तदभावपक्षे अनुस्वार एव श्रूयते, नाम यस्मिन् पक्षे परसवर्णः न भवति, यतः विकल्पेन खलु परसवर्णविधिः एषः, अतः तत्र अनुस्वारस्य एव श्रवणं भवति। अतः त्वं करोषि इति तत्र रूपं सिद्धं भवति इत्यर्थः। समीचीनम्। तत्र अग्रे विशिष्टः कश्चन विचारः वर्तते। ततः पूर्वं रूपाणि द्रष्टव्यानि, क्रमशः अन्यानि अपि रूपाणि सन्ति, यथा संयन्ता, संयन्ता, संवत्सरः, संवत्सरः, यंलोकं, यंलोकम्, इमानि उदाहरणानि सन्ति। तर्हि एतेषाम् उदाहरणानां विषये उक्तं किं मूले पश्यन्तु। अत्रेति व्याख्याता कथयति अत्रेति नाम अत्र अनुस्वारस्य पक्षे अनुनासिकाः यवलाः इति, नाम केषु प्रयोगेषु ये प्रयोगाः अत्र उक्ताः वर्तन्ते। त्वं करोषि, त्वं करोषि इति इतः अग्रे यानि उदाहरणानि सन्ति। एवं किल? तर्हि कथयति एकैकस्य तत्र रूपसिद्धिविवेचनं करोति व्याख्याता। किं कथयति पश्यन्तु। संयन्तेति स्थिते मोनुस्वारः नाम मकारस्य स्थाने अनुस्वारो भवति। का स्थितिः जाता? संयन्ता, नैव अनुस्वारः जातः चेत् संयन्ता। अत्र च सम् इति एकं पदं भवति, यन्ता इति द्वितीयं पदं भवति। यं धातोः तृजन्तः प्रयोगः, तृचप्रत्ययान्तः प्रयोगः कः? यन्ता इति। अतः समयन्ता इत्यस्याम् अवस्थायां मोनुस्वारः इत्यनेन मकारस्य स्थाने अनुस्वारः विधीयते। संयन्ता तत्र कथयति तस्य परनिमित्तभूतयकारसवर्णः अनुनासिकः एव यकारो भवति आन्तर्यात् इति। एवं खलु? नाम परसवर्णः इत्युच्यते खलु विकल्पेन, कस्य? अनुस्वारस्य। केन? वापदान्तस्य इत्यनेन। अतः सः यकारसवर्णः अनुनासिकयकारः नाम परस्य सवर्णः। परः कः अत्र? यन्ता इत्यस्य यकारः, तस्य सवर्णी कः? तस्य अनुनासिकः ञ इति। अन्येपि तस्य सवर्णिनः स्युः तस्य यकारस्य, परन्तु प्रकृते तु अनुनासिकः यः वर्तते स एव अनुस्वारस्य स्थाने भवितुम् अर्हति। कुतः? यतोहि अनुस्वारः स्वयम् अनुनासिकस्थानीयः खलु, अतः तस्य स्थाने अनुनासिकस्थानवान् एव कश्चन वर्णः आगन्तुं शक्नोति। य इति इत्यस्य अपरः सवर्णी ञ इति अनुनासिकः ञ इत्यपि भवति। तत्र अस्माभिः पूर्वं पठितमेव किल, तन्नाम तत्र संज्ञाप्रकरणे यवलाः द्विधाः, तेन अनुनासिकाननुनासिकास्ते द्वयोर्द्वयोः संज्ञाः इत्युक्तं खलु।
नाम अनुनासिकभेदाः अपि यवलानां सन्ति इत्यर्थः। अतः सः अनुनासिकः ञ इति अत्र अनुस्वारस्य स्थाने आगच्छति। अतः पश्यन्तु उदाहरणे पुस्तके मूले पश्यन्तु तत्र अनुस्वारस्य स्थाने ञ इति अनुनासिकचिह्नयुक्तः य इति वर्णः आगतः अस्ति। अतः संयन्ता एवं रीत्या उच्चारणं कर्तव्यम्। एवं खलु तदेव उक्तवान्। तथा च संयन्तेति रूपं नाम संयन्ता इति रूपं सिद्ध्यति इत्यर्थः। पक्षे यस्मिन् पक्षे परसवर्णः न भवति, यतः वापदान्तस्य इत्यनेन विकल्पः खलु आरब्धः। अतः परसवर्णाभावे तत्र संयन्ता नाम अनुस्वारः तथैव तिष्ठति इत्यर्थः। एवं किल। द्वितीयम् उदाहरणं दत्तं संवत्सरं संवत्सरः संवत्सरः इति तत्र स्थितिं दर्शयति। किं संवत्सर इति स्थिते ततः अपि मूलस्थितिः का संवत्सर। सम् इति प्रादिः भवति, अत्र पूर्वपदत्वेन प्रयुक्तः भवति, समासः अत्र भवति। समीचीनः वत्सरः संवत्सरः, सम्यक् वत्सरः संवत्सरः, समन्तात् वत्सरः संवत्सरः, एतादृशः प्रसङ्गानुरोधेन अर्थः कर्तुं शक्यः। कदाचित् तस्यैव पोषकः अपि भवति, भिन्नार्थं नापि प्रापयति सः प्रादिः। अस्तु, एवं तर्हि तत्र अनुस्वारः आदौ भवति, मोनुस्वारः संवत्सर इति स्थिते मोनुस्वारः इत्यनेन अनुस्वारः लब्धः, तदनन्तरं कथयति व्याख्याता कथयति अनुस्वारस्य परसवर्णः अनुनासिको वकारः इति। अनुस्वारः यः वर्तते तस्य स्थाने परसवर्णः अनुनासिकः वकारः एव भवति। अतः स च तदेव वकारस्य सवर्णी अस्ति, पुनः अनुनासिकोऽपि वर्तते, अतः उम इति अनुस्वारस्य स्थाने आगच्छति। अतः संवत्सरः पक्षे न भवति इति कृत्वा संवत्सरः इत्येव प्रयोगः भवति इत्यर्थः। समीचीनम्। अग्रे कथयति यं लोकम् इति स्थिते, नाम तत्रापि तत्र साक्षात् पदद्वयमस्ति, समासः नास्ति। एकं पदं यम् इति अस्ति। यद् इति दकारान्तस्य शब्दस्य सर्वनामशब्दस्य पुंलिङ्गे तत्र द्वितीया विभक्तेः एकवचने यम् इति भवति। एवं खलु, अम् इति प्रत्ययः तत्र भवति, अतः अन्ते मकारः श्रूयते। अतः यमलोकम् इत्यवस्थायां मकारस्य स्थाने अनुस्वारो भवति, मोनुस्वारः इत्यनेन। अतः यं लोकम् इति स्थितिः, नाम कस्यचित् वाक्यस्य अंशः अयं द्वितीयान्तः, यद्यपि लोकशब्दः पुल्लिङ्गे व्यवह्रियते, एवं किल। अतः यं लोकम् अहं गच्छामि, तं लोकं भवानपि आगच्छतु इति किमपि कस्यचन वाक्यस्य एते पदे स्तः। अस्तु, तर्हि उच्यते यं लोकम् इति स्थिते अनुस्वारस्य परसवर्णः अनुनासिकः लकारः, यां लोकमिति रूपं। सम्यक्, लकारस्यापि भेदद्वयं भवति इति पठितम् अस्माभिः। तर्हि अनुस्वारः अनुनासिकः इति चेत् तस्य स्थाने अनुनासिकः एव अयम् आगत्य तिष्ठति इत्यर्थः। समीचीनम्। अतः यं लोकं, यस्मिन् पक्षे अनुस्वारो न भवति तस्मिन् पक्षे तु यं लोकम् इत्येव, नैव परसवर्णः यस्मिन् पक्षे न भवति तस्मिन् पक्षे तु यं लोकम् इत्येव रूपम् इत्यर्थः। समीचीनम्। अग्रे कथयति परसवर्णाभावे तु अनुस्वार एव इत्यर्थः, नाम यस्मिन् पक्षे परसवर्णत्वं न भवति। एवं किल। केन?
वा पदान्तस्य इत्यनेन एव, यतः परसवर्णस्य विकल्पः खलु आरब्धः, तत्र सर्वत्रापि अस्माभिः अनुस्वारयुक्तानि एव रूपाणि दृष्टानि। संयन्ता, संवत्सरः, यंलोकं। परसवर्णयुक्तानि तु संयन्ता, संवत्सरं, यंलोकम्। एवं रीत्या उच्चारणे अपि भेदः भवति, लेखने तु स्फुटः भेदः ज्ञायते एव। एवं किल इति एतावान् विशेषः परसवर्णप्रपञ्चे अस्मिन् अस्माभिः दृष्टः। वापदान्तस्य इति सूत्रस्थश्च। इदानीम् अग्रे अन्यत् सूत्रम् आरप्स्यते। एवं खलु तत्र मोनुस्वारः इति त्रयोविंशतितमं सूत्रं पठितं खलु अष्टमाध्यायस्य तृतीयपादस्य। ततः साक्षात् अग्रिमं सूत्रं नैव, ततः अग्रिमात् अग्रिमं सूत्रम् इदानीं पठ्यते। किम्? आम्, ततः अग्रिमं सूत्रं तु नश्चापदान्तस्य झलि अष्टाध्याय्यां। ततः अग्रिमं सूत्रम् इदानीं पठनीयम् अस्ति। तच्च सूत्रम् एवं वर्तते। मोराजी समः क्वौ इति। तत्र पदच्छेदं पश्यामः। मः इति प्रथमान्तं व्याख्यातारं पश्यन्तु। सः पदपरिचयं कारयन् अस्ति। मः इति प्रथमान्तं नाम सूत्रे अन्यानि अपि पदानि पश्यामः। राजी इति अस्ति। राजी इति राज इत्यस्य राज जकारान्तस्य सप्तमी विभक्तेः एकवचनं भवति राजी। ततः समः, समः इति षष्ठी विभक्तेः एकवचनं भवति। अवयवषष्ठी अस्ति तत्र, तद् ज्ञास्यते। क्वौ क्वि, क्वि इति इकारान्तस्य शब्दस्य सप्तमी विभक्तेः एकवचनं भवति। क्वि क्वौ इति कस्य शब्दस्य? क्वि इत्येतस्य शब्दस्य इति पदपरिचयः। अस्तु, अष्टाध्याय्यां क्व इदं सूत्रं वर्तते, वयं पश्यन्तः स्मः। तत्र गतसूत्रेभ्यः कस्य कस्य अनुवर्तनं शक्यम् इति अधुना अस्ति तत्र द्रष्टव्यं। तत्र कथयति मोनुस्वारः इत्यतः म इति स्थानषष्ठ्यन्तम् अनुवर्तते। तत्र स्थानषष्ठी आसीत् खलु मोनुस्वारः इत्यत्र। कुतः? अतएव सूत्रार्थः तत्र लब्धः खलु। कः? मस्य स्थाने मान्तस्य पदस्य। एवं खलु, नाम मकारान्तं यत् पदं तस्य यः मकारः, तस्य मकारस्य स्थाने इति खलु अर्थः लब्धः तत्र। अतः स्थानषष्ठ्यन्तं तद् यथावत् अत्रापि अनुवर्तते इत्यर्थः। ततः उच्यते सम इति अवयवषष्ठी। तत्पूर्वमपि उक्तं, नाम सम इत्यत्र तु स्थानषष्ठी नास्ति, सा तु अवयवषष्ठी अस्ति। सम्यक् कथयति प्रत्ययग्रहणपरिभाषया क्विग्रहणे क्विप्रत्ययान्तलाभः। एवं खलु प्रत्ययग्रहणे तदन्ताः ग्राह्याः। सा परिभाषा पूर्वं बहुषु विचारेषु श्रुता अस्माभिः। साक्षात् मूले तु एतावता न पठिता वर्तते, परन्तु सम्यक् श्रुता वर्तते पूर्वं। प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम् इत्येवम्। एवं किल। तर्हि तदेव क्विप् इति कश्चन प्रत्ययः। क्विप् इति प्रत्ययः। अतः क्विबन्तं किमपि अत्र ग्राह्यं। किं ग्राह्यं? तत्तु अचिरेणेव ज्ञास्यते। सूत्रार्थस्फुटता यदा भविष्यति तदा। अतः कथयति किं? तदाह, किमाह, क्विबन्त इत्यादिना म एवेति। मूले पश्यन्तु, सूत्रार्थं पश्यन्तु। क्विबन्तौ राजतौ परे। राजतौ इत्यत्र स्थिपानिर्देशः अस्ति सूत्रार्थे। राजी इति इकानिर्देशः वर्तते सूत्रे।
इकानिर्देशः नाम इक्प्रत्यययोजनेन धातोः निर्देशः कृतः वर्तते। नैव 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 सूत्रे इकानिर्देशः नास्ति, क्षन्तव्यः। सूत्रे तु शुद्धः राजधातुः एव गृहीतः, तस्य प्रकृतिपदनुकरणं विधाय सप्तमीविभक्तेः एकवचनं प्रयुक्तं वर्तते, राजि इति। प्रकृतिपदनुकरणविषयश्च अस्माभिः पूर्वं किञ्चित् चर्चितः। अदुसोमात् इको गुणवृद्धिः इत्यादिः वा स्यात्। भवतु नाम एवं। तर्हि कः सूत्रार्थः कः? कुवन्ते राजतौ। राजतौ इत्यत्र तु ष्टिपानिर्देशः कृतः अस्ति, तत्र संशयो नास्ति। राजृदीप्तौ इति वस्तुतः धातुः भवति, तन्निर्देशार्थम् अत्र ष्टिपप्रत्ययः आश्रितः। तच्च अयञ्च विषयः अस्माभिः एतेदत्युट्सु इत्यादि सूत्रपठनवेलायां पठितः वर्तते। भवतु। एवञ्च तत्र उच्यते, सूत्रार्थं वयं पश्यन्तः स्मः। कुवन्ते राजतौ परे कोऽर्थः? अर्थात् तादृशः राज इति जकारान्तः धातुः परतः अपेक्षितः अथवा परे अपेक्षितः। यः क्विबन्तः स्यात्, नाम यस्मात् क्विप् इति प्रत्ययः विहितः स्यात्, क्विबन्तः राजधातुः परतः अपेक्षितः। कथयति? समोमस्य, नाम सम् इति यः अस्ति, सम् इति कश्चन प्रादिः अस्माभिः प्रादिषु पठितः, प्रादयः इत्यत्र। समोमस्य नाम सम् इत्यस्य यः मकारः, एवं किल? अतएव समः इत्यत्र षष्ठी या अस्ति सा षष्ठी अवयवषष्ठी वर्तते इत्यर्थः। एवं खलु? अतः किमुच्यते? समोमस्य नाम सम् इत्यस्य यः मकारः तस्य इत्यर्थः। अग्रे किमुक्तं? म एव स्यात्, नाम मकारः एव भवति इति। अयं मः इति विधीयमानं प्रथमान्तं पदं यद् वर्तते मः इति, तत्सूत्रे एव वर्तते। पश्यन्तु, मो सन्धिवशात् तत्र ओ श्रूयते, वस्तुतः सः मः इत्येव। वस्तुतः मः इत्यत्रापि सः व्यञ्जनरूपः म इति वर्णः एव, अकारः तत्र उच्चारणार्थः। सम्यक्। म एव इति नाम तर्हि आहत्य किं ज्ञातम् अस्माभिः? नाम सम् इति उपसर्गात् अथवा प्रादयेः परतः अथवा सम् इत्यस्मात् परे यदा राजधातुः भवति, कीदृशः? क्विप् प्रत्ययान्तः, तदा सम् इत्यस्य यः मकारः तस्य मकारादेशः एव भवतु इति। तर्हि जिज्ञासा जायते, किं भोः, मकारादेशेन किं लब्धं, किं वा प्रयोजनम् इति चेत् कथयति व्याख्याता, न त्वनुस्वार इत्यर्थः। एवं खलु? नाम अनुस्वारः नाम पूर्वेण केनचन पठितेन विधिना यदि तस्य अनुस्वारविधानम् अथवा अनुस्वारत्वं प्राप्यमाणं भवति सम्राज् इत्यवस्थायां, तर्हि सः अनुस्वारो न भवेत्, सः मकारः मरूपेण एव तिष्ठेत्। तदर्थम् एतत् सूत्रारम्भः इत्यर्थः। एवं किल? तर्हि तदेव अग्रे उच्यते, मस्य मविधानम् अनुस्वारनिवृत्त्यर्थम् इति भावः। नाम मस्य म विधानं पुनरपि मोनुस्वारः इत्यनेन प्राप्यमाणः यः अनुस्वारः तस्य बाधः जायेत। एवं किल? तस्य निवृत्तिः स्यात्, अयं म रूपेण एव तिष्ठेत् इत्येतदर्थम्। सम्यक् इति सूत्रार्थः। तदधुना उदाहरणं साधनीयम्। उदाहरणं किं साधनीयं? सम्राट् इति, अर्थात् सम्राट् इति उदाहरणं साधनीयम्। कथयति? राजृदीप्तौ। सम्यक्, रुदित् धातुः सः, नाम ऋ वर्णः
अस्य इतिसंज्ञकः अस्ति इत्यर्थः। उच्यते सम्पूर्वात् सम् इत्यस्मात् सम् उपसर्गपूर्वकत्वात् राजधातोः उच्यते सत्सु द्विषदृहदुह इत्यादिना सूत्रेण क्विप् इति प्रत्ययः विधीयते। इदं सूत्रम् अग्रे पठिष्यते। कृदन्तेषु क्विप् प्रत्ययः तर्हि का स्थितिः जायते? सम् राज क्विप् एवं किल। ततः अग्रे कथयति व्रश्च इति षत्वं व्रश्च सृज मृज यजराजभ्राजच्छ्रांशः इत्यनेन षत्वम् अर्थात् राज इत्यत्र यः जकारः अस्ति तस्य स्थाने षकारः भवति। अपि च क्विप् प्रत्ययः अस्ति खलु तस्य सर्वलोपः भवति। कथं? पकारस्य इति संज्ञा हलन्त्यम् इत्यनेन लोपः, ककारस्य लशक्वतद्धिते इत्यनेन इति संज्ञा लोपः, लोपविधायकस्तु तस्य लोपः इत्येव। इकारः उच्चारणार्थः, अवशिष्टः कः? वकारः, तस्य वेरप्रुक्तस्य इति अग्रे सूत्रं पठिष्यते। तेन लोपो भवति, किमपि नावशिष्टं। तर्हि किमर्थम् एषः क्विप् प्रत्ययः अत्र विहितः इति चेत् क्विप् इति कृत् प्रत्ययः। कीदृशः प्रत्ययः? कृत्। कृदन्तत्वं राजधातुः अथवा समुपसर्गपूर्वकः राजधातुः कृदन्तत्वं प्राप्नुयात्, एतदर्थं सः क्विप् अत्र विहितः। यद्यपि तस्य अन्यानि अपि प्रयोजनानि सन्ति, तत्र कित्करणस्य प्रयोजनम् अस्ति, पित्करणस्य प्रयोजनम् अस्ति। वकारः तत्र पठितः, पुनः वेरप्रुक्तस्य इत्यनेन लोपः कृतः, तस्य सर्वस्यापि प्रयोजनम् अस्ति। परन्तु सः स्वयं न दृश्यते, आत्मनः बलिदानमेव करोति। तर्हि तस्य बलिदानं किमर्थं? यथा भारतीयाः सैनिकाः राष्ट्रनिर्माणार्थं स्वस्य विलोपमेव कुर्वन्ति, बलिदानमेव यच्छन्ति तथा सैनिकाः हासः कुतः आगच्छति चेत् अहम् एताम् उपमां समीचीने स्थले न कुर्वन्नस्मि इति ज्ञातवान् अस्मि, तथा किञ्चित् तथा भाति तद्वत् पाणिनिना अपि तादृशाः सैनिकाः प्रत्ययरूपाः निर्मिताः ये शब्दरूपेण राष्ट्रस्य निर्माणं कुर्वन्ति स्वस्य विलयम् एव कृत्वा एवं खलु। अतः तत्र अयं यः क्विप् वर्तते सः लुप्यते, अतः सः लोपं प्राप्नोति। तर्हि किं तस्य प्रयोजनं किं विधानस्य इति चेत् प्रयोजनमुच्यमानमासीत्, सः कृतसंज्ञकः, एवं खलु। कृत् प्रत्ययः यस्मात् कृतः भवति तस्य प्रातिपदिकसंज्ञा भवति। केन? कृत्तद्धिर्समासाश्च। एवञ्च राज इति यः धातुः आसीत् सः धातुः क्विप् प्रत्ययस्य विधानकारणात् अधुना प्रातिपदिकं सम्पन्नम्। अतः तस्मात् इदानीं सुबादयः प्रत्ययाः भविष्यन्ति, न तु तिङादयः प्रत्ययाः। क्विपः अभावे तु तिङादयः भवन्ति। राजते, राजेते, राजन्ते, राजसे, राजेते, राजध्वे, राजे, राजावहे, राजामहे इत्यादीनि रूपाणि तत्र भवन्ति। परन्तु कश्चन धातुः प्रातिपदिकत्वेन अथवा शब्दस्वरूपत्वेन परिवर्त्यते कृतप्रत्ययस्य कारणात्। यथा भू इति धातुं स्वीकुर्वन्तु, ततः क्विप् प्रत्ययः क्रियते, तदा तत् प्रातिपदिकत्वेन सिद्धं भवति। भूः इति प्रथमाविभक्तेः एकवचने रूपं भवति, पृथ्वी इत्यर्थः। द्विवचने भुवौ, बहुवचने भुवः, भुवं, भुवौ, भुवः, भुवः इत्यादीनि रूपाणि भवन्ति। तत्रैव क्रियापदं यदा भवति क्विप् न भवति यत्र, तत्र तु भवति, भवतः, भवन्ति इत्यादीनि रूपाणि भवन्ति। सोऽयं व्यत्यासः भवद्भिः उत्तरोत्तरम् इतोपि अवलोकयिष्यते, तस्य परिचयः प्राप्स्यते मन्थरं शास्त्रे भवताम् अस्यां शास्त्रोक्तायाम् अस्यां व्यवस्थायाम् इतोपि भवताम् अग्रे प्रवेशः भविष्यति। अतः तद्विषये किञ्चिदत्र मया उक्तं भवताम् असंशयार्थम्। अस्तु, तर्हि क्व स्मः? सम्राज् कथयति व्रश्च इति षत्वम्, अर्थात् राज इत्यत्र यः जकारः तस्य जकारस्य स्थाने षकारः भवति। तत्र अर्थवदग्रहणेन अनर्थकस्य ग्रहणम् इत्यत्र व्रश्च इति सूत्रे
राजेः पृथग्भ्राजेः ग्रहणाज्ञापकात् इति पङ्क्तिः बहुद्भिः स्मर्येत इति अहं विश्वसिमि। तत्र इदं सूत्रम् अस्माभिः प्रसङ्गानुरोधेन किञ्चित् चर्चितं किं व्रश्च इति सूत्रम्। अतः अस्य सूत्रस्य श्रवणमपि प्रथमतया नास्ति भवताम् इति अहं भावयामि। भवतु। एतेन षत्वं विहितं। तर्हि का स्थितिः जाता? सम्राश् अग्रे जष्ट्वेन डत्वं केन झलाञ्जषोन्ते षकारस्य स्थाने तदेव डकारः आगच्छति आन्तर्तम्यात्। सम्राड् चिर्त्वं डकारस्य वावसाने इत्यनेन चिर्त्वं भवति। अतः सम्राट् सम्राट् सम्राड् इति रूपद्वयमपि प्रथमाविभक्तेः एकवचने भवति। अत्रोच्यते अत्र मोनुस्वारो न भवति, नाम मकारस्य अनुस्वारविधानं प्रकृते न भवति इत्यर्थः। अतः मकारः तथैव तिष्ठति। एतत् सूत्राभावे तु तस्य अनुस्वारो भवति स्म। अतः संराट् इति अनिष्टः प्रयोगः लप्स्यते स्म। प्रयोगस्तु सम्राट् इत्येव अपेक्षितः। अतः मोराजी समः क्वौ इति सूत्रारम्भः कृतः। क्वौ क्वौ अर्थात् क्विपि इत्यर्थः। क्वि इत्यनेन तत्र क्विप् इति प्रत्ययः विवक्षितः। समीचीनम्। इति एतत् सूत्रगतः विचारः सम्पन्नतामगात्। इदानीं तत्र अग्रिमं सूत्रम् अस्माभिः आरभ्यते। अग्रिमं सूत्रं भवति तत्र साक्षात् मोराजी समः क्वौ इत्यस्मात् अग्रिममेव अष्टाध्याय्यां सूत्रं भवति। हेमपरे वा पदच्छेदः द्रष्टव्यः। हे इति ह शब्दस्य सप्तमी विभक्तेः एकवचनम् अस्ति। मपरे मपरे इत्यत्रापि सप्तमी विभक्तिः एकवचनम् अस्ति। कस्य शब्दस्य? मपर इति शब्दस्य। वा इति प्रथमान्तं नैव अव्ययं भवति, अव्ययपदं। तत्र तु प्रथमा द्वितीया इत्यादि विचारः एव न भवति। तथापि पदत्वं तस्य भवति। यतः सुप् आगच्छति तस्य लुक् भवति। परन्तु सुप् तत्र सर्वसामान्यः अस्याः एव विभक्तेः वर्तते इति वक्तुं न शक्यते। अस्तु, कुतः? यतः सर्वत्र समानमेव रूपं भवति इत्येतदर्थम्। तर्हि हेमपरे वा। ततः प्रकृते किं किम् अनुवर्तते इति तु द्रक्ष्यामः। आदौ पदच्छेदः नाम विग्रहः द्रष्टव्यः। मपरे इत्यस्य विग्रहः कथम् इति चेत् मकारः परः यस्मात् सः मपरः तस्मिन् मपरे इति। प्रकृते मपरे नाम प्रकृतसूत्रे मपरे इति हे इत्यस्य विशेषणं भवति। हे इत्यत्र का विभक्तिः? सप्तमी। तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा उपतिष्ठते। कः अर्थः लभ्यते? हकारे परे। सम्यक्। तस्य विशेषणम् अस्ति सूत्रे। किं? मपरे इति। तर्हि कीदृशे हकारे परे? मपरे हकारे परे। अर्थात् मकारः परतः अस्ति अथवा मकारः परः अस्ति यस्मात् हकारात् तादृशः हकारः परतः अपेक्षितः इति सूत्रार्थे अयं बोधः भविष्यति। सारल्याय पूर्वं किञ्चित् उक्तं तत्र। भवतु। कथयति अग्रे। व्याख्यातारं पश्यन्तु। मोनुस्वारः इत्यतः मः इति षष्ठ्यन्तम् अनुवर्तते।
मोराजिसमः कौ इत्यतः मः इति प्रथमान्तम् अनुवर्तते। द्वयोः अपि मः मः इत्यनयोः पदयोः अनुवर्तनम् अत्र भवति। मोनुसारः इत्यतः अनुवर्तते यः सः षष्ठ्यन्तः, तत्पदं षष्ठ्यन्तं। मोराजिसमः कौ इत्यतः अनुवर्तते मः इति तत्प्रथमान्तं। समीचीनं। मोराजिसमः कौ इत्यतः अनुवृत्तिः यस्य तत्र तु अकारः उच्चारणार्थः इति अस्माभिः पूर्वं दृष्टमेव। मोनुसारः इत्यत्र तु उच्चारणार्थः नास्ति, तत्र तु म इति व्यञ्जनरूपस्य षष्ठीविभक्तेः एकवचनं तद् इति। अग्रे कथयति। महापरः यस्मादिति विग्रहः तद् उक्तमेव पूर्वं। कस्य विग्रहः? मपरः इत्यस्य। तत्र च सप्तमी मपरे इति। तदाह मपरे इत्यादिना तत्र उच्यते मपरे हकारे परे मस्य म एव स्याद्वा इति। नाम म इत्यस्मात् परतः कस्य सः म इति नोच्यते, यस्य कस्यापि म भवेत् खलु। तर्हि तस्य मस्य नाम यः मकारः अस्ति तस्य मकारस्य मकारः एव भवति, परन्तु यदि तस्मात् मकारात् परतः तादृशः हकारः भवेत् यस्मात् हकारादपि परतः मकारः स्यात् इति अर्थः। समीचीनम्। उदाह्रियते किम्? मूले पश्यन्तु, तत्र आदौ तत्र धातुद्वयं कथयति। ह्वल ह्मलचलने किं ह्मलयति, किं ह्मलयति इति। एवं खलु धातुद्वयं पठितवान् खलु। ह्वल ह्मलचलने नाम एतद् धातुद्वयं चलनार्थे वर्तते इति। एवं खलु। परन्तु अनयोः एकः एव धातुः अस्माकम् अपेक्षितः। कः? ह्मल। तर्हि ह्वल इति धातुः अत्र कुतः स्वीकृतः इति चेत् तद्विषये तस्य सम्बन्धः वार्तिकेन सह अस्ति। तत्र यवलपरे यवलावेति वक्तव्यमिति वार्तिकं यदा आचरेण पठिष्यते तेन सह तस्य सम्बन्धः वर्तते। कस्य? ह्वल इत्यस्य। सद्यः वयं तु ह्मल इति धातुमादाय चिन्तनं करिष्यामः। एवं खलु। व्याख्यातारं पश्यन्तु। ह्मलयति इति ण्यन्ताल् लट् नाम ह्मल् इति धातुः भवति। तत्र अकारस्य अकारः तत्र न भवति, लकारान्तः सः धातुः। कः? मूले यः द्वितीयः पठितः कः? ह्मल् इति। ह्मल इति नाम अकारः अनुनासिकत्वात् लुप्यते। ह्मल् इति सः धातुः। तर्हि तदेव उच्यते। नाम क्रियापदं किं? ह्मलयति इति कथ्यते। ण्यन्ताल् लट् नाम णिजन्तात् लटि ह्मलयति इति रूपं सिद्ध्यति इत्यर्थः। ह्मल् णिच् ह्मल इ ह्मलि लटितपिष्यपि गुणे अयादेशे ह्मलयति इति रूपं भवति। यथा पठति पाठयति तद्वद् ह्मल इत्यस्य ह्मलयति इति रूपं भवति। एवं खलु। लट् लकारे अयं चौरादिकस्थः एव यदि गणः तर्हि तु स्वार्थे अत्र चौरादिकस्थः चुरादिगणस्थः एव यदि अयं धातुः तर्हि तु स्वार्थे अत्र णिच्। तर्हि पठति पाठयति इति वदन् तर्हि स्वाभाव्येन एव ह्मलयति इति रूपम् अत्र भविष्यति। सम्यक्। परन्तु केषु केषु गणेषु अयं धातुः वर्तते इति एकवारं द्रष्टव्यम्, अथवा तिङन्ताधिकारे स्पष्टी भविष्यति। अग्रे कथयति। नाम प्रक्रियासम्बद्धं किञ्चन विचारं कथयति। ज्वाला ह्वाला ह्माला नमाम ज्वाला ह्वाला ह्मल नमाम् अनुपसर्गाद्वा इति मित्वाण्णौ मितां ह्रस्वः इति।
नाम तत्र धातुः कः ह्वल् इति। ह्वल् इति क्षन्तव्यः हमल् इति धातुः। हमल् इति धातौ इति धातोः णिच् खलु विहितः। णिच् अस्ति णित् अतः अतोपधायाः इत्यनेन हमल् इत्यत्र विद्यमानः यः उपधायाम् अकारः तस्य अकारस्य वृद्धिः स्यात्। हमाल इति स्यात्। यतः पठ णिचि सति पाठी इति धातुः सिद्ध्यति। तद्वदत्रापि हमल् इत्यस्मात् णिचि सति हमाली इति धातुः स्यात्, सनादिधातुः स्यात्। तर्हि हिमालयति इत्यस्मात् हमालयति इति रूपं स्यात्, पाठयति इति वत्। परन्तु तथा तु क्रियापदं न श्रूयते। क्रियापदं कथं श्रूयते? हमलयति इत्येवं रीत्या क्रियापदं श्रूयते। तर्हि कथं वा तत्र अतोपधायाः इति वृद्धेः अभावः स्यात्? तर्हि तत्र उच्यते वृद्धिः भवति परन्तु गणसूत्रमस्ति किं नाम तत्र अग्रे पठिष्यते। गणेषु एव तद् गणसूत्रं पठिष्यते। ज्वल ह्वल हमल नमाम् अनुपसर्गाद्वा इति मित्वा णौमितां ह्रस्व। नाम एतेन गणसूत्रेण अस्य धातुः नाम अत्र अस्मिन् गणसूत्रे परिगणिताः सन्ति ये धातवः तेषां धातूनां मित्वातिदेशः उच्यते। मित्वं मितश्च ये भवन्ति धातवः तेषां ह्रस्वः मितां ह्रस्वः इत्यनेन उच्यते। अतः हमालयति इत्यत्र वृद्ध्या दीर्घः लब्धश्चेदपि तत्र विद्यमानस्य आकारस्य मितां ह्रस्वः इत्यनेन ह्रस्वः भवति। पुनरपि हमलि इत्येव णिजन्तः धातुः सः तत्र लभ्यते इति तिङन्ताधिकारस्थः कश्चन विशेषः अत्र उक्तः। विस्तरेण तु तिङन्ताधिकारे पठिष्यते। सद्यः एतत् भवद्भिः श्रुतं चेदपि पर्याप्तम्, अवगतं चेत्तु बहु उत्तमं, नावगतं चेदपि चिन्ता नास्ति। अस्माकं विचारस्तु भिन्न एव अस्तु। तर्हि रूपसिद्धिः तु कर्तव्या खलु। पश्यन्तु मूले किं का स्थितिः? किं हमलयति। तत्र किम् इत्यत्र मकारः अस्ति किम् इति शब्दस्य अन्ते। सम्यक्। ततः परतः हकारः अस्ति वा? यतः हेमपरे वा इत्यस्य सूत्रस्य अत्र प्रवृत्तिः अस्माभिः क्रियमाणा अस्ति खलु। तर्हि तस्य निमित्तानि सर्वाणि सन्ति वा तद्द्रष्टव्यं खलु इति चेत् सत्यं। किम् इत्यत्र यः मकारः तस्मात् परतः हकारः अस्ति। सम्यक्। तस्मात् हकारादपि परतः मकारः अस्ति वा इति चेत् अस्ति। यतः मपरे हकारे परे इत्युक्तं खलु। नाम तादृशः हकारः मकारात् परतः स्यात् यस्मात् हकारादपि परतः मकारः स्यात् इति खलु उक्तम्। अतः प्रकृते यानि निमित्तानि अपेक्षितानि सन्ति हेमपरे वा तानि निमित्तानि सर्वाणि अपि सन्ति। अतः अस्य मकारस्य अनुस्वारः प्राप्तः आसीत् परन्तु एतेन मकारविधानमेव क्रियते विकल्पेन। सम्यक्। तर्हि सः मकारः तथैव तिष्ठति। किम हमलयति इति रूपं सिद्धं भवति। पक्षे तु यत्र अस्य मकारस्य मकारः न तिष्ठति तत्र तु किं हमलयति इति रूपं भवति। सम्यक्। अतः एतद्यद् वदामः खलु वयं सामान्यतया नाम व्यञ्जनं यदा परतः भवति तदा मकारस्य अनुस्वारः एव भवति सर्वथा। सः नियमः सार्वत्रिकः न। एतादृशानि विकल्पस्थलानि अपि तत्र द्रष्टव्यानि। यथा सम्राट् तत्र पदान्ते सतोपि मकारस्य अनुस्वारो न भवति विशेषविधानसामर्थ्यात्। किं हमलयति इत्यत्र पदान्ते सतोपि मकारस्य अनुस्वारो न भवति विशेषविधानसामर्थ्यात्। क्वचित् विकल्पः क्वचित् नित्यतया एव मकारः तिष्ठति। एवं किल। क्वचित् तु अनुस्वारः एव भवति।
अतः तत्सर्वम् अस्मान् आगत्य सूचयति व्याकरणं। सम्यक्। अस्तु इति तत्र हेमपरे वा इति सूत्रगतः विचारः पठितः, तस्य उदाहरणं चापि अस्माभिः पठितम्। इदानीं वार्तिकं पठ्यमानम् अत्र वर्तते। सूत्रगतः विशेषः समाप्तः, परन्तु सूत्रगतस्य कस्यचित् विषयस्य सम्बन्धः अत्र भविष्यति। नाम ततः किमपि अनुवृत्त्या अस्माभिः अत्र स्वीकर्तव्यं भविष्यति। तत्र वार्तिकम् अस्ति। यवलपरे यवलावेति वक्तव्यम्। तत्र यवलपरे इति यवलपर इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपं वर्तते। यवलाः इति द्वितीयं पदं वर्तते। तत्र प्रथमा विभक्तिः वर्तते, बहुवचनं च वर्तते। वा इति अव्ययम्, इति अव्ययं वक्तव्यमिति प्रथमान्तम्। समीचीनं। विग्रहः द्रष्टव्यः। यवलपरे इत्यस्य विग्रहं कथयति व्याख्यातारं पश्यन्तु। किं कथयति? यवलाः पराः यस्मादिति विग्रहः। यवलाः पराः एवं खलु। यस्मात् सः यवलपरः, बहुव्रीहिः अस्ति। तस्मिन् यवलपरे इति। सम्यक्। सः कः इति चेत् गतसूत्रात् नाम हेमपरे वा इत्यस्मात् सूत्रात् हे इत्यस्य अनुवर्तनम् आगच्छति, इत्यस्य अनुवर्तनं भवति। तर्हि सूत्रे नाम हेमपरे वा इत्यत्र हे इत्यस्य विशेषणम् आसीत् किं? मपरे। इदानीम् एतद्वार्तिकं प्रति यदा हे इति अनुवृत्त्या लब्धं तदा तस्य विशेषणं भवति किं? यवलपरे। अतः एव वार्तिकार्थः एवं भवति। पश्यन्तु व्याख्यातारं। यवलपरे हकारे परे, अर्थात् तादृशः हकारः परतः अपेक्षितः, यस्मात् परतः यकारः स्यात् अथवा वकारः स्यात् अथवा लकारः स्यात्। तादृशे हकारे परतः सूत्रानुसारं तु तादृशः हकारः परतः अपेक्षितः आसीत्, यस्मात् परतः मकारः भवतु। परन्तु अधुना तादृशः हकारः परतः अपेक्षितः, यस्मात् परतः अथवा यकारः भवेत् अथवा वकारः भवेत् अथवा लकारः भवेत् इति। कथयति? मस्य यवलाः वा स्युः। तत्र यवलाः इति अस्ति खलु। यश्च वश्च लश्च यवलाः, इतरेतरयोगद्वन्द्वः वर्तते तत्र। नाम मकारस्य स्थाने यवलाः स्युः, नाम यकारः वा वकारः वा लकारो वा भवति। तर्हि अत्र हकारः कस्मात् परतः अपेक्षितः, कस्मात् परे अपेक्षितः इति चेत् मकारात् परे एव अपेक्षितः। यतः प्रकृते मौनुसार इत्यतः मः इति षष्ठ्यन्तम् अनुवर्तते, ततः मस्य इति अर्थः लभ्यते। एवं खलु। अतः मकारात् परतः अयं हकारः अपेक्षितः। कीदृशः? यस्मात् परतः यकारः स्यात् अथवा वकारः स्यात् अथवा लकारः स्यात्। तादृशे हकारे परतः अस्य मकारस्य, यः मकारः हकारात् पूर्वम् अस्ति, तस्य स्थाने यकारो वा भवति, लकारो वा भवति, वकारो वा भवति इति। समीचीनम्। इति वार्तिकस्य अर्थः। अधुना
अनेकस्मिन् प्राक्तने प्रकरणे भवद्भिः अनेकवारं श्रुतं सूत्रं यथासङ्ख्यमनुदेशसमानमिति अग्रे पठनीयम् अस्ति, परन्तु ततः पूर्वम् अवतरणिकात्वेन किञ्चित् अहं कथयामि। मकारस्य हकारे परतः यकारः भवतु, वकारः भवतु अथवा लकारः भवतु, क्षन्तव्यः यवलाः, अर्थात् यकारः भवतु, वकारः भवतु, लकारः भवतु इति उच्यते। कदा? यदा हकारात् परतः यकारः भवति अथवा वकारः भवति अथवा लकारः भवति इति खलु उच्यते। तर्हि अस्य मकारस्य तादृशहकारे परतः अस्य मकारस्य स्थाने यकारः भवतु वा, वकारः भवतु वा, लकारः भवतु वा इति जिज्ञासा जायते। यतः वार्तिकेन तु युगपत्त्रयः अपि विहिताः। किं युगपत्त्रयोऽपि स्युः वा इति चेत् न, एकस्मिन् समये एकः एव भविष्यति। तर्हि त्रिषु एकस्मिन् समये एक एव भविष्यति इति कथं इति अस्ति, इति अस्तु, परन्तु एकः एव भविष्यति इति तेषु त्रिषु यवलेषु कः सः एकः अस्य मकारस्य स्थाने भविष्यति इति जिज्ञासा जायते। तर्हि तत्र उच्यते हकारात् परतः ये वर्णाः परिगणिताः त्रयः यवलाः, तेषु यदा प्रथमः परतः भविष्यति तदा अस्य मकारस्य स्थाने ये विहितः त्रयाः के यवलाः, तेषु प्रथमः एव अस्य मकारस्य स्थाने भविष्यति। ज्ञायते? यदि हकारात् परतः यकारः अस्ति तर्हि अस्य मकारस्य स्थाने यकारः एव भविष्यति प्रथमः। यदि हकारात् परतः द्वितीयः वकारः अस्ति तर्हि अस्य मकारस्य स्थाने वकारः एव द्वितीयः भविष्यति। यदि हकारात् परतः लकारः अस्ति तृतीयः तर्हि अस्य मकारस्य स्थाने लकारः एव तृतीयः भविष्यति इति कश्चन सिद्धान्तः। परन्तु कथमेवमुच्यते? किं तत्र प्रमाणम् इति चेत् भवतां श्रुतपूर्वं प्रमाणं व्याख्यादिषु चर्चितम् इदानीं पठ्यते तदेवं। तत्र सूत्रं यथासङ्ख्यमनुदेशः समानाम्, तत्सूत्रं यत्सूत्रं यजोयवायावः इत्यत्र स्मृतम्, अन्यत्रापि बहुत्र स्मृतं, व्याख्यात्रा च उक्तं यत् एजोयवायावः इत्यत्र एव पठितुं युक्तम् इदं सूत्रं यथासङ्ख्यमनुदेशः समानाम् इति। तथापि ग्रन्थकारेण अत्र तत्सूत्रं पठ्यमानं वर्तते। अस्तु, पदच्छेदः सर्वादौ द्रष्टव्यः। यथासङ्ख्यम् इति पदम् अव्ययपदं भवति। कथम् अव्ययत्वम् इति चेत् यथार्थे अव्ययीभावः अत्र भवति। तञ्च अव्ययीभावं वयं समासप्रकरणे पठिष्यामः। अव्ययं विभक्तिसमीपसंवृद्धि इत्यादिना सूत्रेण अव्ययीभावसमासः पठ्यते। सः अव्ययीभावसमासः यथासङ्ख्यम् इत्यत्र वर्तते। सङ्ख्याम् अनतिक्रम्य यथासङ्ख्यम् इति अर्थः भवति। यथा तत्र उदाह्रियते किं? यथाशक्ति, शक्तिम् अनतिक्रम्य यथाशक्ति, अर्थात् शक्तेः अतिक्रमणम् अकृत्वा। एवं प्रकृतेपि सङ्ख्याम् अनतिक्रम्य यथासङ्ख्यं, नाम सङ्ख्याक्रमः यः वर्तते, सङ्ख्याक्रमगतसम्बन्धः यः वर्तते तम् अनतिक्रम्य, नाम तस्य अतिक्रमणम् अकृत्वा, नाम सङ्ख्यासम्बन्धमर्यादायामेव स्थित्वा इत्यर्थः। विशेषस्तु उदाहरणेषु स्पष्टीभविष्यति। पूर्वं च कश्चन विशेषः स्पष्टः अप्यस्ति, पूर्णतया अधुना स्पष्टः भविष्यति। एवं किल? अनुदेशः, अनुदेशः इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। तस्य कः अर्थः? वक्ष्यते समानाम्
इति सम इत्यस्य शब्दस्य तत्र षष्ठीविभक्तेः बहुवचनान्तं रूपं भवति इति। समीचीनं। तर्हि व्याख्याता अनुसर्तव्यः। कथयति साम्यमिह सङ्ख्यातो विवक्षितम्। समानां नाम येषु साम्यं वर्तते ते समाः, तेषां समानाम्। अतः कीदृशं साम्यम् अत्र विवक्षितमिति चेत् सङ्ख्यातः साम्यम् अपेक्षितं, नाम सङ्ख्यागतं साम्यम् अपेक्षितं। यथा स्थानिनः यदि चत्वारः सन्ति, आदेशाः अपि यदि चत्वारः सन्ति, तर्हि उभयत्र चतुस्सङ्ख्याकाः वर्तन्ते इति कृत्वा तत्साम्यम् अस्ति। निमित्तानि अपि तावन्ति एव सन्ति यदि क्वचित्, तर्हि तदपि साम्यं वर्तते। यदि सङ्ख्यायां भेदः आधिक्यं वा न्यूनता वा, तर्हि तन्न साम्यं, तत् स च न विषयः अस्य सूत्रस्य अपि। अस्तु, तर्हि साम्यमिह सङ्ख्यातः विवक्षितम्। अनुदेशः इत्यस्य अर्थः उच्यते, अनुदेशः विधानम् इति। कथयति समानाम् इति कर्मणि, यदि कर्मणि षष्ठी, कश्चन शास्त्रीयः विचारः उच्यमानः वर्तते, सः श्रोतव्यः। यद्यपि यथासङ्ख्यमनुदेशः समानाम् इति विषयं भवन्तः एचोयवायावः इत्यतः आरभ्य अथवा इको एणचि इत्यतः अपि आरभ्य शृण्वन्तः सन्ति। अतः अस्य सूत्रस्य कार्यं किम् इति भवन्तः जानन्ति। सद्यः अत्रैव मया अपि उक्तमेव, नाम मकारस्य स्थाने प्रथमः यकारः एव भवति यदि हकारात् परतः प्रथमः यकारः अस्ति यवलेषु इति अस्माकं तत्र स्पष्टता अस्ति एव। अतः वक्ष्यमाणः यः सूत्रार्थः तस्य प्रत्यक्षतया न परोक्षतया वा स्यात्, परन्तु भवताम् अर्थबोधः अस्ति। अतः तदागम्यतां किञ्चित् सैद्धान्तिकं कथयन् अस्ति व्याख्याता, तद् श्रूयताम्। कश्चन संस्कारः भविष्यति अग्रिमे प्रकरणेषु पौर्वापर्यसम्बन्धद्वारा तत्र बोधः भविष्यति। सद्यः यावच्छक्यं बोधः कर्तव्यः, अन्यथा श्रोतव्यं। कथं विचाराः व्याख्यात्रा उपस्थाप्यमानाः वर्तन्ते इति। कथयति समानाम् इति यदि कर्मणि षष्ठी, कर्तृकर्मणोः कृति इति अग्रे कर्मणि षष्ठीविधानम् अस्माभिः पठिष्यते। सम्यक्। तर्हि प्रकृते समानाः ये सन्ति अथवा समाः ये वर्तन्ते ते कर्मरूपाः वर्तन्ते। ते के वर्णाः एव, सङ्ख्यागताः वर्णाः अथवा सङ्ख्यापरिच्छिन्नाः वर्णाः अथवा सङ्ख्याद्वारा परिगणिताः सङ्ख्येयाः, स्थानिनो वा आदेशाः वा निमित्तानि वा इति। तत्र समानाम् इति यदि कर्मणि षष्ठी, तर्हि स्थान्यादिभिः समसङ्ख्यानां यत्र विधानं, नाम यत्र स्थान्यादयः पठिताः वर्तन्ते तैः सह समसङ्ख्यानां केषाम् आदेशानां वा अथवा निमित्तानां वा यत्र विधानं, सद्यः आदेशानाम् इत्येव चिन्तयन्तु, स्थान्यादिभिः समसङ्ख्यानाम् आदेशानाम् इति अध्याहृत्य तत्र चिन्तयन्तु यत्र विधानं, यथा एचोयवायावः इत्यादौ। एवं किल, एचः अयवायावः भवन्ति, तत्र स्थानिनः के सन्ति, एचः सन्ति, आदेशाः के सन्ति, अयवायावः इत्येते सन्ति इत्यादि। तत्रैव यथा सङ्ख्यप्रवृत्तिः स्यात्। नाम यदि कर्मणि षष्ठी आश्रीयेत क्व समानाम् इत्यत्र समशब्दः, तत्र षष्ठीविभक्तेः बहुवचनान्तः सः प्रयोगः।
एवं खलु। अपि च अस्य समानाम् इत्यस्य चर्चा सर्वादिगणे करिष्यते, अतः समानाम् इति पदं सम्यक्तया बुद्धौ स्थापयन्तु। सद्यः स्थापयन्तु, पुनः विस्मृतं चेत् चिन्ता नास्ति। तत्र पुनः स्मारिते सति ग्रन्थकारः स्वयमेव स्मारयिष्यति, पुनः स्मारिते सति समानाम् इति पदपरिचयः पुनः भविष्यति, विशेषेण भविष्यति, विचारान्तराय च भविष्यति, अथवा विचारान्तरे कर्तव्ये च भविष्यति इति। अस्तु, इतः अग्रे पुनः पठनीयं वर्तते। समानाम् इति कर्मणि षष्ठी। अत्र पूर्वपक्षः यः उपस्थाप्यमानः वर्तते, ततः पुनः विचारः कर्तव्यः भविष्यति। सद्यः अद्यतनपाठाय अत्रैव अस्माभिः विरामः दीयते। उपसंहरणं क्रियते, मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हल् सन्धिप्रकरणस्यास्य तत्र दशम एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।